श्रीरामकथाकथनम् एवं बहुविधां चिन्तां चिन्तयित्वा महाकपिः संश्रवे मधुरं वाक्यं वैदेह्याव्याजहारः। राजा दशरथो नाम रथकुञ्जरवाजिमान् पुण्यशीलो महाकीर्तिः ऋजुरासीन्महायशाः। राजर्षीणां गुणश्रेष्ठस्तपसा चर्षिभिः समः चक्रवर्तिकुले जातः पुरन्दरः समो बले अहिंसारतिरक्षुद्रो घृणी सत्यपराक्रमः। मुख्यश्च इक्ष्वाकुवंशस्य लक्ष्मीवान् लक्ष्मीवर्धनः। पार्थिवव्यञ्जनैर्युक्तः पृथुश्रीः पार्थिवर्षभः। पृथिव्यां चतुरन्तायां विश्रुतःसुखदःसुखी। तस्य पुत्रः प्रियो ज्येष्ठस्ताराधिपनिभाननः। रामो नाम विशेषज्ञश्रेष्ठः सर्वधनुष्मतां। रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता। रक्षिता जीवलोकस्य धर्मस्य च परन्तपः। तस्य सत्याभिसन्दस्य वृद्धस्य वचनात् पितुः। सभार्यः सह च भ्रात्रा वीरः प्रव्राजितो वनम्। तेन तत्र महारण्ये मृगयां परिधावता। राक्षसाः निहताः शूरा बहवः कामरूपिणः। जनस्तानवधं श्रुत्वा हतौ च करधूषणौ। ततस्त्वमर्षापहृता जानकी रावणेन तु। वञ्चयित्वा वने रामं मृगरूपेण मायया समार्गमाणस्तां देवीं रामसीतामनिन्दिताम्। आससादवने मित्रं सुग्रीवं नाम वानरं। सुग्रीवेण प्रतिज्ञातं सीतायाः परिमार्गणं। सुग्रीवस्यापि रामेण हरिराज्यं निवेदितं। ततः सवालिनं हत्वा रामः परपुञ्जयः। प्रायच्छत्कपिराज्यं तत् सुग्रीवाय महाबलः। सुग्रीवेणापि सन्दिष्टा हरयः कामरूपिणः। दिक्षु सर्वासु तां देवीं विचिन्वन्ति सहस्रशः। अहं सम्पाति वचनात् शतयोजनमायतम्। तस्या हेतोर्विशालाक्ष्याः सागरं वेगवान् प्लुतः। यथा रूपां यथा वर्णां यथा लक्ष्मीं विनिश्चिताम्। अस्रौषं राघवस्याहं सेयम् आसादिता मया। विरराम एवं मुक्त्वा असौ वाचं वानरपुङ्गवः। जानकी चापि तच्छ्रुत्वा विस्मयं परमं गता। ततः सा वक्रकेशान्ता सुकेशी केशसंवृतम् उन्नम्य वदनं भीरुः शिंशुपावृक्षमैक्षत। निशम्य सीतावचनं कपेश्च दिशश्च सर्वाः प्रदिशश्च वीक्ष्य स्वयं प्रहर्षं परमं जगाम। सर्वात्मना राममनुस्मरन्ति। सतिर्यगूर्ध्वं च तथापि अधस्तात् निरीक्षमाणा तमचिन्त्यबुद्धिं। ददर्श पिङ्गाधिपतेरमात्यं वातात्मजं सूर्यमिवोदयस्तम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे एकत्रिंशः सर्गः।